साधनपादः साधनपादः तपस्वाध्याय ईश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्या अस्मिता राग द्वेष अभिनिवेशाः क्लेशाः अविद्या क्षेत्रमुत्तरेषां प्रसुप्त तनु विच्छिन्न उदाराणाम् अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्यातिर् अविद्या दृग्दर्शनशक्त्योर् एकात्मदेव अस्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथारूढो अभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयाः तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्ट जन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः ते ह्लाद परितापफलाः पुण्यापुण्य हेतुत्वात् परिणाम ताप संस्कार दुःखैर् गुणवृत्तिविरोधाश्च दुःखमेव सर्वं विवेकिनः हेयं दुःखम् अनागतं द्रष्टृदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रिया स्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यं विशेषाविशेष
विशेषाविशेष लिङ्गमात्रालिङ्गानि लिङ्गमात्रालिङ्गानि गुणपर्वाणि गुणपर्वाणि द्रष्टा द्रष्टा दृशिमात्रः दृशिमात्रः शुद्धोऽपि शुद्धोऽपि प्रत्ययानुपश्यः प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्त्योः स्वरूपोपलब्धि हेतुः संयोगः तस्य हेतुरविद्या तदभावात् संयोगाभावो हानं तदृशेः कैवल्यं विवेकख्यातिर् अविप्लवा हानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानात् अशुद्धिक्षये ज्ञानदीप्तिर् आविवेकख्याते यमनियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयो अष्टावङ्गानि तत्राहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रहाः यमाः जाति देश काल समयानवच्छिन्नाः सार्वभौमा महाव्रतं शौच संतोष तपः स्वाध्याय ईश्वर प्रणिधानानि नियमाः वितर्क बाधने प्रतिपक्ष भावनम् वितर्काहिंसादयः कृतकारित अनुमोदिताः लोभ क्रोध मोहपूर्वकाः मृदु मध्य अधिमात्राः दुःखाज्ञान अनन्तफलाः इति प्रतिपक्ष भावनम्
अहिंसा प्रतिष्ठायाम् अहिंसा प्रतिष्ठायां तत्सन्निधौ तत्सन्निधौ वैरत्यागः वैरत्यागः सत्यप्रतिष्ठायाम् सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायाम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् सर्वरत्नोपस्थानं ब्रह्मचर्यप्रतिष्ठायाम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः वीर्यलाभः अपरिग्रहस्थैर्ये अपरिग्रहस्थैर्ये जन्मकथन्ता जन्मकथन्ता सम्बोधः सम्बोधः शौचात् शौचात् स्वाङ्गजुगुप्सा स्वाङ्गजुगुप्सा परैरसंसर्गः परैरसंसर्गः सत्त्वशुद्धौ सत्त्वशुद्धौ सौमनस्य ऐकाग्र्य इन्द्रियजय आत्मदर्शन आत्मदर्शन योग्यत्वानि च संतोषात् अनुत्तमः सुखलाभः कायेन्द्रियसिद्धिर् अशुद्धिक्षयात् तपसः स्वाध्यायात् इष्टदेवता संप्रयोगः समाधिसिद्धिर् ईश्वरप्रणिधानात् स्थिरसुखम् आसनं प्रयत्नशैथिल्य अनन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोर् गतिविच्छेदः प्राणायामः बाह्याभ्यन्तरः स्तम्भवृत्तिर् देशकालसंख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तर विषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावरणम् धारणासु च योग्यता मनसः स्वविषय असंप्रयोगे चित्तस्य स्वरूपानुकार इव इन्द्रियाणां प्रत्याहारः ततः परमा पश्यतेन्द्रियाणाम् इति श्रीपातञ्जले योगशास्त्रे साधनपादः समाप्तः।